दीपमहालक्ष्मीदेव प्रोक्ष मण्डपादिपं सम्प्रोक्ष स्थलानि च सम्प्रोक्ष आदौ निर्विघ्नेन परिसमाप्त्यर्थम् महागणपति पूजां च करिष्ये। ओं सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटो विघ्नराजो गणाधिपः धूम्रकेतुर्गणाध्यक्षः बालचन्द्रो गजाननः द्वादशैतानि नामानि यपडे च शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा संग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अभीप्सितार्थसिद्ध्यर्थं पूजितो यस्सुरैरपि सर्वविघ्नच्यते तस्मै गणाधिपतये नमः। ओं गणानां त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणान् ब्रह्मणस्पत आनशृण्वन्नोतिभिः सीदसादनम् अस्मिन् बिम्बे